अस्माकं वीरपुत्राणां स्मरणम् आयाति ये स्वयेगे अस्माकं स्वतन्त्रता आनयन्ति स्म। अस्माकं स्वतन्त्रता कथा संघर्षस्य समर्पणस्य त्यागस्य च कथा अस्ति। सुभाषबोसः, सरदार वल्लभभाई पटेलः, भगत सिंह, राजगुरु, सुखदेवः, चंद्रशेखर आझाद प्रकारेण असंख्य स्वाधीनता सेनानिनः देशस्य स्वातन्त्र्यार्थं स्वप्राणान् त्यक्तवन्तः। तेषां समूहस्य परिश्रमस्य च कारणात् अद्य वयं स्वतन्त्रता शशामः। अस्माकं देशस्य विविधता एव एतं बलम् अस्ति। भिन्नभाषाभिः, संस्कृतिभिः, धर्मः च वयम् एकं राष्ट्रं स्मः। यत् प्रत्येकम् आह्वानं मिलित्वा सन्मुखी भवति। अद्य अस्माभिः सर्वे प्रतिज्ञा कर्तव्या यत् वयं स्वदेशम् उत्तमस्थानं करिष्यामः। एकः देशः यत्र प्रत्येकं नागरिकः समान अवसरं प्राप्नोति, यत्र सामाजिक न्यायः प्राप्नोति, यत्र च व्यक्तिं स्वास्थ्यपूर्ण क्षमताम् अवसरं प्राप्नोति। अन्तिमे अहं वक्तुम् इच्छामि, वयं सर्वे नूतनं भारतं प्रति गच्छामः। प्रत्येकस्य नागरिकस्य शिक्षा, स्वास्थ्यं, समृद्धिः च समानरूपेति उपलब्धिः भवति। वन्दे मातरं, वन्दे उत्कल जननी। जय हिंद भारतम, जय हिंद संस्कृतम। जय हिंद।